तानि च उवाच। महामते महाप्राज्ञा सर्वशास्त्रविशारदा अक्षीणकर्मबन्धस्तु पुरुषो द्विजसत्तमा। मरणे यज्ञपे जप्यं यञ्च भावमनुस्मरन् परं पदमवाप्नोति तन्निरूहि महामुने। शौनक उवाच। इदमेव महाराज पृष्टवांस्ते पितामह भीष्मं धर्मविदां श्रेष्ठं धर्मपुत्रो युधिष्ठिरम्। युधिष्ठिर उवाच। पितामहा महाप्राज्ञा सर्वशास्त्रविशारदा बृहस्पतिस्तुता देवी वागीशेन महात्मना आत्मानां दर्शयामान सूर्यकोटिसमप्रभम्। सरस्वत्युवाच। वरं वृणुष्य भद्रं ते यत्ते मनसि विद्यते। बृहस्पति उवाच। यदि मे वरदा देवी दिव्यज्ञानं प्रयच्छन्ना। देव्युवाच। हन्तले निर्मलज्ञानं कुमतिध्वंसकारणम् स्तोत्रेणानेन यो भक्त्या मां स्तुवं मनीषिणा। बृहस्पति उवाच। लभन्ते परमं ज्ञानं मत्परैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। सरस्वत्युवाच। त्रिसन्ध्यप्रयतो नित्यं पठे षट्कमुत्तमम् तस्य कण्ठे सदा वासं करिष्यामि न संशयः। शतानी च उवाच। महामते महाप्राज्ञा सर्वशास्त्रविशारदा अक्षीणकर्मबन्धस्तु पुरुषो द्विजसत्तमा। मरणे यज्ञपे जप्यं यञ्च भावमनुस्मरन् परं पदमवाप्नोति तन्निरूहि महामुने। शौनक उवाच। इदमेव महाराज पृष्टवांस्ते पितामह भीष्मं धर्मविदां श्रेष्ठं धर्मपुत्रो युधिष्ठिरम्। युधिष्ठिर उवाच। पितामहा महाप्राज्ञा सर्वशास्त्रविशारदा बृहस्पतिस्तुता देवी वागीशेन महात्मना आत्मानां दर्शयामान सूर्यकोटिसमप्रभम्। सरस्वत्युवाच। वरं वृणुष्य भद्रं ते यत्ते मनसि विद्यते। बृहस्पति उवाच। यदि मे वरदा देवी दिव्यज्ञानं प्रयच्छन्ना। देव्युवाच। हन्तले निर्मलज्ञानं कुमतिध्वंसकारणम्। स्तोत्रेणानेन यो भक्त्या मां स्तुवं मनीषिणा। बृहस्पति उवाच। लभन्ते परमं ज्ञानं मत्परैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। सरस्वत्युवाच। त्रिसन्ध्यप्रयतो नित्यं पठे षट्कमुत्तमम्। तस्य कण्ठे सदा वासं करिष्यामि न संशयः। शतानी च उवाच। महामते महाप्राज्ञा सर्वशास्त्रविशारदा। अक्षीणकर्मबन्धस्तु पुरुषो द्विजसत्तमा। मरणे यज्ञपे जप्यं यञ्च भावमनुस्मरन्। परं पदमवाप्नोति तन्नेरूहि महामुने। शौनक उवाच। इदमेव महाराज पृष्टवांस्ते पितामह। भीष्मं धर्मविदां श्रेष्ठं धर्मपुत्रो युधिष्ठिरम्। युधिष्ठिर उवाच। पितामहा महाप्राज्ञा सर्वशास्त्रविशारदा। बृहस्पतिस्तुता देवी वागीशेन महात्मना। आत्मानां दर्शयामान सूर्यकोटिसमप्रभम्। सरस्वत्युवाच। वरं वृणुष्य भद्रं ते यत्ते मनसि विद्यते। बृहस्पति उवाच। यदि मे वरदा देवी दिव्यज्ञानं प्रयच्छन्ना। देव्युवाच। हन्तले निर्मलज्ञानं कुमतिध्वंसकारणम्। स्तोत्रेणानेन यो भक्त्या मां स्तुवं मनीषिणा। बृहस्पति उवाच। लभन्ते परमं ज्ञानं मत्परैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। सरस्वत्युवाच। त्रिसन्ध्यप्रयतो नित्यं पठे षट्कमुत्तमम्। तस्य कण्ठे सदा वासं करिष्यामि न संशयः। शतानी च उवाच। महामते महाप्राज्ञा सर्वशास्त्रविशारदा। अक्षीणकर्मबन्धस्तु पुरुषो द्विजसत्तमा। मरणे यज्ञपे जप्यं यञ्च भावमनुस्मरन्। परं पदमवाप्नोति तन्नेरूहि महामुने। शौनक उवाच। इदमेव महाराज पृष्टवांस्ते पितामह। भीष्मं धर्मविदां श्रेष्ठं धर्मपुत्रो युधिष्ठिरम्। युधिष्ठिर उवाच। पितामहा महाप्राज्ञा सर्वशास्त्रविशारदा बृहस्पतिस्तुता देवी वागीशेन महात्मना आत्मानां दर्शयामान सूर्यकोटिसमप्रभम्। सरस्वत्युवाच। वरं वृणुष्य भद्रं ते यत्ते मनसि विद्यते। बृहस्पति उवाच। यदि मे वरदा देवी दिव्यज्ञानं प्रयश्चन्ना। देव्युवाच। हन्तले निर्मलज्ञानं कुमतिध्वंसकारणम् स्तोत्रेणानेन यो भक्त्या मां स्तुवं मनीषिणा। बृहस्पति उवाच। लभन्ते परमं ज्ञानं मत्परैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। सरस्वत्युवाच। त्रिसन्ध्यप्रयतो नित्यं पठे षट्कमुत्तमम् तस्य कण्ठे सदा वासं करिष्यामि न संशयः। शतानी च उवाच। महामते महाप्राज्ञा सर्वशास्त्रविशारदा अक्षीणकर्मबन्धस्तु पुरुषो द्विजसत्तमा मरणे यज्ञपे जप्यं यञ्च भावमनुस्मरन् परं पदमवाप्नोति तन्नेरूहि महामुने। शौनक उवाच। इदमेव महाराज पृष्टवांस्ते पितामह भीष्मं धर्मविदां श्रेष्ठं धर्मपुत्रो युधिष्ठिरम्। युधिष्ठिर उवाच। पितामहा महाप्राज्ञा सर्वशास्त्रविशारदा बृहस्पतिस्तुता देवी वागीशेन महात्मना आत्मानां दर्शयामान सूर्यकोटिसमप्रभम्। सरस्वत्युवाच। वरं वृणुष्य भद्रं ते यत्ते मनसि विद्यते। बृहस्पति उवाच। यदि मे वरदा देवी दिव्यज्ञानं प्रयश्चन्ना। देव्युवाच। हन्तले निर्मलज्ञानं कुमतिध्वंसकारणम् स्तोत्रेणानेन यो भक्त्या मां स्तुवं मनीषिणा। बृहस्पति उवाच। लभन्ते परमं ज्ञानं मत्परैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। सरस्वत्युवाच। त्रिसन्ध्यप्रयतो नित्यं पठे षट्कमुत्तमम् तस्य कण्ठे सदा वासं करिष्यामि न न संशयः। शतानी च उवाच। महामते महाप्राज्ञा सर्वशास्त्रविशारदा। अक्षीणकर्मबन्धस्तु पुरुषो द्विजसत्तमा। मरणे यज्ञपे जप्यं यञ्च भावमनुस्मरन् परं पदमवाप्नोति तन्निरूहि महामुने। शौनक उवाच। इदमेव महाराज पृष्टवांस्ते पितामह। भीष्मं धर्मविदां श्रेष्ठं धर्मपुत्रो युधिष्ठिरम्। युधिष्ठिर उवाच। पितामहा महाप्राज्ञा सर्वशास्त्रविशारदा। बृहस्पतिस्तुता देवी वागीशेन महात्मना। आत्मानां दर्शयामान सूर्यकोटिसमप्रभम्। सरस्वत्युवाच। वरं वृणुष्य भद्रं ते यत्ते मनसि विद्यते। बृहस्पति उवाच। यदि मे वरदा देवी दिव्यज्ञानं प्रयश्चन्ना। देव्युवाच। हन्तले निर्मलज्ञानं कुमतिध्वंसकारणम्। स्तोत्रेणानेन यो भक्त्या मां स्तुवं मनीषिणा। बृहस्पति उवाच। लभन्ते परमं ज्ञानं मत्परैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। सरस्वत्युवाच। त्रिसन्ध्यप्रयतो नित्यं पठे षट्कमुत्तमम्। तस्य कण्ठे सदा वासं करिष्यामि न संशयः। शतानी च उवाच। महामते महाप्राज्ञा सर्वशास्त्रविशारदा। अक्षीणकर्मबन्धस्तु पुरुषो द्विजसत्तमा। मरणे यज्ञपे जप्यं यञ्च भावमनुस्मरन् परं पदमवाप्नोति तन्निरूहि महामुने। शौनक उवाच। इदमेव महाराज पृष्टवांस्ते पितामह। भीष्मं धर्मविदां श्रेष्ठं धर्मपुत्रो युधिष्ठिरम्। युधिष्ठिर उवाच। पितामहा महाप्राज्ञा सर्वशास्त्रविशारदा। बृहस्पतिस्तुता देवी वागीशेन महात्मना। आत्मानां दर्शयामान सूर्यकोटिसमप्रभम्। सरस्वत्युवाच। वरं वृणुष्य भद्रं ते यत्ते मनसि विद्यते। बृहस्पति उवाच। यदि मे वरदा देवी दिव्यज्ञानं प्रयश्चन्ना। देव्युवाच हन्तले निर्मलज्ञानं कुमतिध्वंसकारणम्। स्तोत्रेणानेन यो भक्त्या मां स्तुवं मनीषिणा। बृहस्पति उवाच लभन्ते परमं ज्ञानं मत्परैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यं महामाया प्रसादता। सरस्वत्युवाच त्रिसन्ध्यप्रयतो नित्यं पठे षट्कमुत्तमम्। तस्य कण्ठे सदा वासं करिष्यामि न संशयः। इति श्रीसरस्वत्यष्टकं सम्पूर्णम्।